सर्वेभ्यः नमस्काराः। राम राम राम। महान् प्रमोदविषयः अद्य अस्माकं मध्ये श्री प्रणव घनपाटी महोदयः अत्र उपस्थिताः सन्ति। ते अमेरिकादेशे एव जन्म प्राप्य तत्रैव शाला अध्ययनं कलाशाला अध्ययनं समाप्य बैचलर्स इन कंप्यूटर साइंस कृतवन्तः। मास्टर्स अपि इदानीं कृतवन्तः जार्जिया टेक् मध्ये। उन्नतोन्नत कलाशालासु अध्ययनं प्राप्य गूगल मध्ये कार्यं कुर्वन्तः आसन्। इदानीम् अमेज़ान् मध्ये गच्छन्ति। एतत् सर्वं विशेषविषयः नास्ति। विशेषविषयः यदस्ति तत्र यूटी आस्टिन् मध्ये यदा पठन्तः आसन् तदा प्रथमवर्षे एव पूर्ण चतुर्वर्षाणामपि पाठं पठितवन्तः। अनन्तरं किं करणीयमिति चिन्तयित्वा पूर्णतया ऋग्वेद यजुर्वेद गणान्तं मूलादारभ्य गणान्तं पूर्णं मननं कृतवान्। एवं तेन सहैव शास्त्राभ्यासमपि अस्माकं ज्येष्ठ आचार्याः ये सन्ति अस्माकं शङ्कराचार्याणां मातामहः तत्र मुनिद्रव्यशास्त्रिणां समीपे एवं सर्वेषाम् आचार्याणां समक्षे मुल्लैवासल् वर्याणाम् आचार्याणां समक्षं वेद भाष्य अध्ययनं शास्त्राध्ययनं काव्यानाम् अध्ययनमपि कृत्वा इदानीं संस्कृतिसंस्कारसेवां कर्तुम् उद्युक्ताः सन्ति। तदर्थं तेभ्यः वयं पुनः स्वागतं उक्त्वा धन्यवादः प्रवेशं कृत्वा कृपया पाठयन्तु इति भवतां नैरुष्यं सर्वत्र विदुषस्य प्रचारः सर्वत्र भवेत्। इत्युक्ते ज्ञानस्य प्रसारः सर्वत्र, विदुष्यमिति न ज्ञानस्य प्रसारः सर्वत्र।